परमात्मने नमः। श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः। अर्जुन उवाच, ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विता तेषामिष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच, त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा, सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयो यं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवा यक्षरक्षांसि राजसा, एतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जना, दम्भाहंकार संयुक्ता कामराग बलान्विता, कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः। मां चैवान्तः शरीरस्थं तां विद्यासुरनिश्चया, आहारस्त्वपि सर्वस्य भवति प्रियः। यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु, आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धना, रस्यास्निग्धाः स्थिरा हृद्या, आहाराः सात्विकप्रिया, कट्वं ललवणातुष्ण तीक्ष्णरुक्षविदाहिनः, आहाराराजसस्येष्टा दुःखशोकामयप्रदा, यातयाममगतरसं भूतिपर्युषितं च यत्, उच्छिष्टम् अपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिः यज्ञो विधिदृष्टो य इच्छ्यते, यष्टव्यम् एवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थम् अपि चैव यत्, इच्छ्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं। विधिहीनम् अशिष्टान्नं मन्त्रहीनम् अदक्षिणं, श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञ पूजनं शौचमाजवं, ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्, स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविग्रहः, भावसंशुद्धिः इत्येतत् तपोमानसमुच्यते। श्रद्धया परया तत्त्वं तपस्तत्त्रिंविधं नरैः, अफलाकाङ्क्षिभिः युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत्, क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। मूढग्राहेणात्मनो यत्
क्रीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसम् उदाहृतं दातव्यमिति यद्दानं दीयते नुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतं अदेशकाले यद्दानं अपात्रेभ्यश्च दीयते आसत्कृतम् अवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादो मृत्युदाहृत्य यज्ञदानतपः क्रिया प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यनाभिसन्धाय फलं यज्ञतपः क्रिया दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते आश्रद्धयाहुतं दत्तं तपस्तप्तं कृतं च यत् असत् इत्युच्यते पार्थ न च तत्प्रीत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ अष्टा